येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वयं ह्यः किं किं द्युप्रागपागुतप्रतीचो यत् इति सूत्रपर्यन्तं वयं ह्यः पठितवन्तः। अद्य वयम् अग्रे गच्छामः। कन्थायाष्ठक् इति अग्रिमं सूत्रम्। कन्थायाष्ठक् कन्थायाष्ठक् इति अग्रिमं सूत्रम्। तत्र कन्थायाः ठक् इति द्विपदं सूत्रम्। कन्थायाः ठक् इति द्विपदं सूत्रम्। ठक् प्रत्ययविधायकं सूत्रमेतत्। कन्थाया ठक् इति ठक् प्रत्ययः विधीयते, विधेयांशः ठक् इति अस्ति। अधिकारः शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते सर्वे तस्य अधिकारसूत्राणि सन्ति। तत्र शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते सर्वे अधिकारसूत्राणि। एतानि अधिकारसूत्राणि कन्थायाः, कन्था इति किमपि एवमस्ति, कश्चन आस्तरणविशेषः, ब्लाङ्केट् सदृश वस्त्रैः निर्मितं किमपि आस्तरणविशेषः कन्था इति। यत्र यत्र शीतकालः भवति यत्र शयनार्थं सर्वम् उपयोगं कुर्वन्ति इति, यदा क्याम्प्स् मध्ये शिबिरेषु सर्वं तस्य उपयोगः भवति, तादृश आस्तरणविशेषः अस्ति किं कन्था इत्युच्यते। तर्हि कन्थायां भवः इति, कन्थायां किं भवति, तत्र एवमस्ति, तिर्यक्स्यूत बहुवस्त्रखण्डसमूहः कन्था इति अस्ति। मनोरमायां पश्यतु, तिर्यक्स्यूत बहुवस्त्रखण्डसमूहः इति। तत्र एवं तत्र तिर्यक्स्यूत बहूनां वस्त्राणां खण्डान् स्वीकृत्य सीवनं कृत्वा यद् आस्तरणरूपेण यत् निर्माणं करोति तत् कन्था इत्युच्यते। तदेव तिर्यक्स्यूत बहुवस्त्रखण्डसमूहः कन्था इति। देशविशेषः इति अन्ये केचन वदन्ति कन्था इति देशविशेषः इति, कस्यचित् देशस्य नाम अस्ति इति केचन वदन्ति। एनिवे तत् किमपि भवतु, तत्र कन्था शब्दात् तत्र भवः इत्यर्थे, तत्र भवः इत्यर्थे किं भवति, ठक् प्रत्ययः भवति इत्यर्थः। कन्था शब्दात् ठक् प्रत्ययः भवति। कन्थायां भवः, तत्र किं भवति भो, यदा एतादृश स्थानेषु किमपि तस्य संस्कृतभाषा
मक्कुणः इति वदति संस्कृतभाषायां। हिन्दीभाषायामपि स्यात् कुत्रचित् अत्र जू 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 इति वदति। कश्चन प्राणिविशेषः यदा वयं वदामः यदा पुरातन यत्र यत्र यदा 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 आसन्दाः भवन्ति पुरातन बेड् इत्यादिकं भवति तत्र कश्चन प्राणिविशेषः भवति तद् तद् एवं दंशनं करोति रक्तं पिबति किं तस्य नाम हिंदी भाषायां अहं न जानामि संस्कृतभाषायां मक्कुणः इत्युच्यते मक्कुणः इति एकः कृष्णवर्णस्य लघु प्राणिविशेषः मशकः इव न तद् फ्लै नास्ति एवमेवं भ्रमणं करोति तद् पुरातनवस्त्रेषु पुरातनसिनिमाशालासु सर्वं भवति यत्र सीट् भवति तत्र भवति तत् किमपि अस्ति सामान्यतः पुरातनचलनचित्रशालासु तद् निश्चयेन भवति स्म पुरातन सीट् मध्ये भवति इदानीन्तनकाले न भवति सर्वं भिन्नमस्ति अस्तु तदेव वस्तुतः कान्थिकः इति कन्थायां जातः इति कन्थाशब्दात् ठक् प्रत्ययः पोस्टल मध्येपि कान्थिकः अस्ति वा इति अग्रे पश्यतु कान्थिकः भवति कन्था इति ठ कन्थायिक ठस्य इकः इति इकादेशः कन्थायिक आकारस्य लोपः आदिवृद्धि कान्थिक इति शब्दः भवति कान्थिक तर्हि उभयदापि अस्ति देशविशेषस्य नाम इत्यपि उच्यते अग्रिमम् उदाहरणम् अग्रिमं वाक्यम् अग्रिमं सूत्रं वर्णौ वुक् इति सूत्रम् वर्णौ वुक् वर्णु तस्य समीपदेशः इति अस्ति वर्णुः समीपदेशो वर्णुः समीपदेशोऽपि वर्णुः एव भवति तद्विषयार्थवाची कन्था शब्दाद् वुक् स्यात् इति अस्ति तत्रापि रूपं समानमेव भवति किमस्ति वर्णुदेशविषयककन्था अर्थात् तत्र पूर्वं किमुक्तं कन्थादेशे जायमानः जातः इति अर्थ एकम् अपरा तु वर्णुदेशस्य कन्थायां जातः इत्यर्थः तदेव तस्य वर्णौ भुक् इति वर्णु समीपदेशः वर्णुः इति वर्णुर्नाम सिन्धुनदः वर्णुः नाम सिन्धुनदः सिन्धुनदी तस्य वर्णु इत्युच्यते अत्र अस्ति वर्णुर्नाम सिन्धुनदः तस्य अदूरभवः इत्यर्थे सुवास्त्वादित्वाद् अणः जनपदे इति लुप् तथा च वर्णुसमीपदेशः वर्णुः इति अस्ति तत्रापि वर्णु इति शब्दः देशवाची तस्य अदूरभवः इत्यर्थे किं भवति तत्र सुवास्त्वादिभ्यः अण् इति सूत्रं वयं पठितवन्तः तेन सूत्रेण अण् प्रत्ययः भवति वर्णुशब्दात् वर्णु इति सिन्धुनदः तर्हि वर्णुशब्दात् अण् प्रत्ययः भवति तस्य अण् प्रत्ययस्य जनपदे लुप् इति सूत्रेण लुप् लोपः भवति तर्हि किं भवति वर्णुः समीपदेशोऽपि वर्णुः भवति अण् प्रत्ययस्य लोपः जातः तर्हि वर्णु समीपदेश वर्णुः इति देशः तस्मिन् या कन्था तद्वाचकादपि वुक् प्रत्ययः इति यावत् तस्मादपि वुक् प्रत्ययः भवति वुक् प्रत्ययः भवति चेत् किं भवति वुक् प्रत्ययरूपे कोऽपि भेदः नास्ति तत्र एतस्य किं रूपं भवति वु अक इति भवति वर्णुशब्दात् किं भवति तत्र किं भवति रूपं तु किं भवति तत्र
वुक् भवति युवरनाकौ इति अक आदेशः भवति वर्णु वर्णु तत्र रूपं दत्तमस्ति वा भवतां पुस्तके मम पुस्तके तस्य रूपमेव नास्ति न महोदय तस्य नास्ति उदाहरणं दत्तं नास्ति न विवरणं नास्ति केवलं विवरणमस्ति उदाहरणं नास्ति तत्र नास्ति तदेव अर्थात् एतदेव वर्णशब्दादेव न भवति कन्थ न तत्र एवं भवति कन्थशब्दः भवति कन्थशब्दाद् वुक् प्रत्ययः भवति वयं कृत्वा पश्यामः न तत्र का चिन्ता आमां कन्था इति शब्दः भवति तत्रापि कन्था एव परन्तु तत्र वर्णदेशे जातः इति वर्णदेशस्य कन्था इति भवति कन्थाशब्दाद् वुक् वर्णौ वुक् इति वर्णौ वुक् इति तत्र सूत्रार्थः तु स्पष्टः अस्ति वर्णसमीपदेशः वर्णुः तस्मिन् या कन्था तद्वाचकात् वु प्रत्ययः इति यावत् तर्हि कन्थाशब्दादेव वुक् प्रत्ययः भवति सूत्रार्थः सः एव वर्णसमीपदेशः वर्णुः तस्मिन् या कन्था तद्वाचकात् वुक् प्रत्ययः इति यावत् इत्यर्थः तर्हि कन्थातः वुक् भवति वुक् भवति चेत् ककारस्य संज्ञालोपः वु इत्यस्य युवोरनाकौ इति अकादेशः तर्हि कन्था अक आतिवृद्धि कान्था अक यस्य इति च इति आकारलोप कान्थक इति भवति कान्थक कान्थकः इति भवति कान्थकः इति भवति पुनः तत्र एवमस्ति तत्र एकं सिद्धान्तकौमुद्याः यथा हि जातं हिमवत्सु कान्थकम् इति एकम् उदाहरणं तत्र दत्तमस्ति तद् किमित्युक्ते तत्र कन्था इति अच्छा कन्थकं न कन्थकः नास्ति तत्र किमस्ति तत्र यथा हि जातं हिमवत्सु कान्थकम् इति अर्थात् यदा पर्वतप्रदेशेषु यदा हिमवत्सु पर्वतप्रदेशेषु यद् आस्तरणमस्ति तस्य अन्तः यः प्राणिविशेषः भवति तदेव पूर्वम् उक्तवान् जू इत्यादि तस्य तदस्ति इति दर्शयति तद् इत्यर्थः तस्य आशयः एषः तत्र एतद् भवति इति दर्शयितुम् एषः शब्दः एतस्य शब्दस्य प्रयोगः इति अस्य कान्थिका इत्यपि रूपमस्ति इति वदति परन्तु अत्र दत्तं नास्ति तथा किमपि अस्तु अव्ययात्यप् इति सूत्रमाप्यम् अव्ययात्यप् अव्ययात्यप् अव्ययेभ्यः तत्र जातः तत्र भवः इत्यर्थे त्यप् प्रत्ययः भवति इति सूत्रार्थः अव्ययात्यप् शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतेषां सर्वेषां तत्र अनुवृत्तिः अस्ति तत्र किं भवति तत्र अव्ययात्यप् इति विशालार्थे भवति तत्र विस्तृतार्थे भवति अव्ययेभ्यः इति अव्ययात् सर्वाद् अव्ययात् त्यप् प्रत्ययः भवति तप् इति अस्ति परन्तु इदानीं किमस्ति तत्र वार्तिककारः तद् किञ्चित् तत्र किञ्चित् सीमितं करोति अमेह क्व तसित्रेभ्यः एव इति अमेह क्व तसित्रेभ्यः एव इति वार्तिककारः तस्य किं करोति तत्र वार्तिकमस्ति तत्र सर्वेभ्यः अव्ययेभ्यः इत्यस्य स्थाने अम इह क्व किं किमस्ति अम इह क्व तसि त्र
एव अव्ययेभ्यः तेप्पु भवति, तेप्पु प्रत्ययः भवति इति परिगणनं कर्तव्यम् इति वार्तिकम्। तदा परिगणनं कर्तव्यम् इति वार्तिकं वदति। अम अम इह क्व तसि प्रत्ययान्त अव्ययम् अनन्तरं पुनः त्रल् प्रत्ययान्तम् अव्ययम्, तत् प्रत्ययान्तः अव्ययम्। एतेषां प्रयोगे एव इति तत्र सीमा मर्यादा भवति। तत्र अम इह क्व तसि त्र, अम इह क्व त्र तसि एभ्यः च एव अव्ययेभ्यः तेप्पु प्रत्ययः इति परिगणनवार्तिकम् इदम् इति उक्तं। परिगणनं करणीयं, तेषामेव परिगणनं करणीयम्, अन्येषां न इति तत्र वार्तिकम्। तत्र एकैकः तत्र अम अन्तिक सह अर्थयोः इत्यपि अस्ति, तत्र विवरणमस्ति। तद् अम इति शब्दः अस्ति। अम शब्दस्य कः अर्थः? अन्तिक, समीपे इत्यर्थः। सः भवः इति अमात्यः, अम इत्युक्ते सः, अथवा अम अन्तिक इति सः, अन्तिक इति समीपे, सः अपि समीपे एव सः इति। यदा एतयोः अर्थयोः अम इति अव्ययस्य प्रयोगः भवति। अम अन्तिक सहार्थयोः इति। अमावसि, अमावस्या, अमान्तिक, मन्त्री इत्यर्थे अमात्यः इति शब्दस्य प्रयोगः भवति। मन्त्री इति मुद्राराक्षसे अमात्यराक्षसः, मुद्राराक्षसे एकं पात्रमस्ति खलु, अमात्यराक्षसः, अमात्यः, अमात्यः इत्युक्ते मन्त्री इत्यर्थः, अमात्यः इत्युक्ते मन्त्री इत्यर्थः। अमाभवः इत्यर्थे अमाभवः तेप्पु प्रत्ययविधायकं सूत्रं स्पष्टमभवत्। अम इह क्व त्र तसि एभ्यः वा अव्ययेभ्यः तेप्पु प्रत्ययः इति परिगणनं वार्तिकमिदम् इति। तर्हि अम सहे समीपे सः वा जातः इत्यर्थः। कथं भवति रूपम्? अम इति शब्दः, अम शब्दात् तेप्प, अमाभवः, तेप्पु मध्ये पकारस्य इत् अस्ति, अमात्य, अमात्य, अमात्य इत्युक्ते अमात्यः, अमात्य इति शब्दात् सुप्रत्यय रुते विसर्गे अमात्यः इति रूपं भवति। इहत्यः इति, इह शब्दात् त्यप् प्रत्ययः, इहत्यः, इह भवः अथवा इह जातः इत्यर्थे इहत्यः इति प्रयोगः अत्र इत्यर्थे। इह, इहत्यः, इहत्यः, इहत्यः इति वदति, इहत्यः इति प्रयोगः। इह जातः अथवा इह भवः इत्यर्थे। इह शब्दात् इह इति अव्ययः, इह इति अव्ययात् त्यप् प्रत्ययः, इह इति अव्ययात् त्यप्, इह त्य। इहत्यः इति प्रयोगः, इहत्यः इति। अग्रिमप्रयोगः अस्ति क्वत्यः, क्वत्यः, क्वत्यः इत्युक्ते कः अर्थः? कुत्रत्यः इत्यर्थः। यदा कोऽपि आगच्छति अहं पृष्ट्वा भवान् क्वत्यः इत्युक्ते भवान् क्वत्यः इत्युक्ते तस्य अर्थः कः? क्व भवः, कुत्र भवः इत्यर्थे, कुत्र भवः, कुत्र जातः इत्यर्थे क्वत्यः इति प्रयोगः भवति। क्वत्यः प्रष्टुं शक्यते, कोऽपि नवीनः दृष्टः तर्हि प्रष्टुं शक्यते तं, किं ए भवान् क्वत्यः इति। तर्हि सः अवगतवान् चेत् योग्यं,
कुत्रत्यः इत्यर्थे क्वत्यः इति क्व इति अव्ययात् त्यप्रत्ययः क्व इति अव्ययात् त्यप्रत्ययः तदनन्तरं अनन्तरं पुनः किम् अस्ति अनन्तरं एतावत् पर्यन्तं डैरेक्ट् अव्ययम् आसीत् त्र इति तसि इति त्र इति प्रत्ययान्तम् अव्ययं तसि इति प्रत्ययान्तम् अव्ययम् इति अव्ययप्रकरणे अस्ति त्र इति भवति तस्य इत्यादिकं भवति चेत् अव्ययशब्दाः भवन्ति तत्र तस्य उदाहरणमस्ति यदा यदा तत्र किमस्ति उदाहरणं ततस्त्यः इति शब्दः ततस्त्यः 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 इति ततः आगतः इत्यर्थे किं भवति ततः आगतः इत्यर्थे ततः इति शब्दः ततः इति शब्दः ततः ततः इति तसि प्रत्ययान्तः शब्दः ततः ततः इति प्रत्ययः तसि पञ्चम्यर्थे भवति ततः आगतः इत्यर्थे ततः आगतः इत्यर्थे ततः इति शब्दात् तत्र ततः इति अव्ययः तत इति अव्ययः त्यप्रत्ययः ततः त्या तत्र विसर्गस्य सकारः भवति विसर्गस्य सकारः भवति चेत् तत्रस्त्यः इति शब्दः भवति तत्रस्त्यः इति शब्दः विसर्जनीयस्य सः त्रल् प्रत्ययान्तः अस्ति तत्रत्यः त्रल् प्रत्ययान्तः अस्ति तत्रत्यः तत्र भवः इत्यर्थे तत्र भवः इत्यर्थे तत्र इति शब्दात् त्रल् प्रत्ययान्तः त्रल् प्रत्ययान्तम् अव्ययम् तत्र त्रल् प्रत्ययान्तम् अव्ययम् तत्र तत्र इति शब्दात् त्यप् प्रत्यये किं भवति तत्रत्य इति शब्दः भवति तत्रत्यः पुल्लिङ्गे तत्रत्यः इति शब्दः भवति तत्र भवः तत्र जातः इत्यर्थे अयं प्रयोगः भवति तत्रत्यः तत्रत्यः इत्यादि शब्दाः भवन्ति कुत्रत्यः इत्यादि प्रयोगाः भवन्ति अमा इति शब्दः तत्र यदा अव्ययप्रकरणं भवद्भिः द्रष्टव्यं सिद्धान्तकौमुद्याः अव्ययप्रकरणे तत्र स्वरादिनिपातम् अव्ययम् इति अस्ति स्वरादिनिपातम् अव्ययम् इति सूत्रमस्ति तत्र स्वरादिगणे अस्ति अमा इति शब्दः स्वरादिगणे पठितः शब्दः अस्ति अव्ययमस्ति अमा इति इतोपि एकम् अपरं सूत्रमस्ति तद्धितश्च असार्वविभक्तिक तद्धितश्च सर्वविभक्तिकः इति सूत्रमस्ति तद्धितश्च सर्वविभक्तिकः इति अव्ययप्रकरणस्य अपरं सूत्रमस्ति तद्धितश्च असार्वविभक्तिकः इति सूत्रेण तत्र अन्येषां सर्वेषाम् अव्ययसंज्ञा अस्ति इह क्वा तस् तसि त्रल् एतत् सर्वं वस्तुतः तद्धितश्च असार्वविभक्तिक इति सूत्रेण एतेषां शब्दानाम् अव्ययसंज्ञा भवति तद् भवन्तः यदा सिद्धान्तकौमुद्याः तत्र अव्ययप्रकरणम् एकवारं पश्यति चेत् एतानि सूत्राणि तत्र सन्ति अव्ययप्रकरणं पठनीयमस्ति सामान्यतः अव्ययप्रकरणस्य किञ्चित् अधिकं ध्यानं न यच्छति तद् आवश्यकमस्ति अग्रे गच्छामः परिगणनं किम् इति प्रश्नः परिगणनं किम् इत्युक्ते एतेषामेव अव्ययानाम् इति किमर्थं परिगणनम् इति एतेषामेव अव्ययानाम् इति किमर्थं परिगणनम् इति अस्ति केषां शब्दानाम् इति
एतेषां शब्दानाम् इति केषां शब्दानाम् अव्ययानाम् इह अम वा इति परिगणनं कर्तव्यम् इति उक्तं खलु। तेन किमस्ति, तेन अन्येषां शब्दानाम् एतद् विहाय अन्येषाम् अव्ययानां प्रयोगे तथा न भवति। यदा उदाहरणं तत्र उक्तमस्ति, प्रत्युदाहरणमस्ति, उपरिष्टाद् भवः औपरिष्टः इति शब्दः। उपरिष्टाद् भवः, उपरिष्टाद् भवः इति औपरिष्टः। औपरिष्टः इति शब्दः तद् कथं भवति इति पश्यतु। तत्र किमस्ति, तत्र अयं नियमः नास्ति। तत्र अन्येषां यदा उपरि इति शब्दः उपरिष्टाद् इति भवति। उपरिष्ट इति शब्दः, उपरिष्टशब्दः अपि अव्ययशब्दः अस्ति। उपरिष्टः इति शब्दः अपि अव्ययप्रत्ययः अपि। तेन परन्तु तत्र किं नास्ति, तेषां तस्य शब्दस्य तत्र उल्लेखः नास्ति, परिगणने नास्ति। परिगणने नास्ति इति कृत्वा ततः किं न भवति, त्यप्रत्ययः न भवति। त्यप्रत्ययः न भवति, तत्र अण् प्रत्ययः भवति। अण् प्रत्ययः भूत्वा कीदृशं रूपं भवति, औपरिष्टः इति रूपं भवति। उपरिष्टः इति शब्दः, उपरिष्टः इति शब्दात् अण् प्रत्ययः भवति। अण् प्रत्ययः भवति चेत् आदिवृद्धि औपरिष्ट इति शब्दः भवति। यस्य इति च इति अकारलोपः औपरिष्ट औपरिष्टः इति भवति। तदेव तत्र उक्तं, तत्र उपरिष्टाद् इति अव्ययस्य परिगणितेषु अनन्तर्भावात् न त्यप् इति मनोरमा। पश्यतु, उपरिष्टाद् इत्यस्य इत्यव्ययस्य किं नास्ति, परिगणितेषु अनन्तर्भावात्। तत्र परिगणितवार्तिक अव्ययानि सन्ति, तत्र अव्ययाः सन्ति, तत्र एतस्य गणना नास्ति इति कृत्वा तत्र किं न भवति, तस्मात् शब्दात् त्यप् प्रत्ययः न भवति, न त्यप्। अणि अण् प्रत्यये औपरिष्ट इति रूपम् इत्यर्थः। औपरिष्ट इति रूपम् इत्यर्थः। तर्हि तत्र पुनः किमस्ति, अग्रे गच्छामः। अव्ययानां भमात्रे टिलोपः इति। अव्ययानां भमात्रे टिलोपः इति वार्तिकम्। तत्र एकः प्रश्नः अस्ति। तत्र प्रसङ्गवशात् एतस्य वार्तिकस्य विवरणम् अस्ति। प्रसङ्गवशात् उपरिष्ट इति अण् तथा भवति, उपरिष्ट अण् भवति। हा, एकनिमेषः। उपरिष्ट तत्र टिलोपः भवति। उपरिष्टशब्दस्य अन्तिम अकारस्य तत्र नियमः अस्ति। अव्ययानां विषये नियमः किञ्चन भिन्नः। अव्ययानां विषये भमात्रे किं भवति, टिलोपः भवति। तत्र उपरिष्ट इति अण् इति टिलोपः अस्ति। तत्र उपरिष्टशब्दस्य अकारस्य टिलोपः अस्ति। स टिलोपः कथम् इति प्रश्नः पृच्छति। तस्यैव उत्तरं तत्र तथा चर्चा अस्ति। पश्यतु, अत्र एकः प्रश्नः अस्ति, मम ध्याने न आगतम्। किमस्ति तत्र अवार्तिकमिदं भमात्रे कथमिह टिलोपः इति। उपरिष्टशब्दात्
उपरिष्टशब्दस्य टिलोपः कथम् इति प्रश्न इति तस्य उत्तरमेव अव्ययानाम् इति। तत्र प्रसङ्गवशात् अव्ययानां भमात्रे टिलोपः इति वार्तिकटिलोपस्य अनित्यतामपि अत्र दर्शयति। अत्र टिलोपः एतेन वार्तिकेन, अनन्तरं पुनः टिलोपस्य अनित्यताम् अपि दर्शयति। तत्र यदा सर्व अव्ययेभ्यः तत्र टिलोपः भवति इति नास्ति, तस्य टिलोपः अनित्यः अस्ति, सः टिलोपः अनित्यः अस्ति तदपि वदति। अत्र टिलोपः अनित्यः इत्यस्य उदाहरणमस्ति तत्र आरात् इति अव्ययमस्ति। आरात् आरात् इति अव्ययम्। आरात् इति शब्दस्य भवन्तः कारकप्रकरणे एषः शब्दः श्रुतः अस्ति, पृथक् विना नाना इति। तत्र समीपे इत्यर्थः अपि अस्ति, दूरे इत्यर्थः अपि अस्ति आरात् इति शब्दस्य। तर्हि आराद् भवः इत्यर्थे तत्र छप् प्रत्ययः भवति। आरात् इति शब्दात् छप् प्रत्ययः भवति। आरात् इति छप् प्रत्ययः भवति। कस्मिंश्चित् गणे अस्ति छप् प्रत्ययः भवति। छप् प्रत्ययः भवति चेत् ईय आदेशः भवति। किं भवति? छप् प्रत्ययः आरादित्यस्य छप् प्रत्ययस्य ईय आदेशः। तर्हि आरात् ईय, आरात् ईय इति भवति चेत् तत्रापि किं भवितव्यमस्ति? आरात् इत्यस्य तेः लोपः भवितव्यमस्ति, तेः लोपः भवितव्यमस्ति, परन्तु तथा न भवति। तत्र आरीयः इति रूपं भवितव्यमस्ति। आरात् ईय, आरात् ईय इति भवति चेत् तत्र आरात् इत्यस्य आत् इति तस्य लोपः भवितव्यः, परन्तु तथा न भवति। आरीयः इति रूपं न भवति, आरातीयः इति रूपमस्ति। आरातीयः। तस्मात् आचार्यः किं वदति? अत्र यः टिलोपः अस्ति, केन सूत्रेण, केन वार्तिकेन? अव्ययानां भमात्रे टिलोपः इति यदस्ति तद् अनित्यं वार्तिकम्, अनित्यनियमः। कुत्रचित् भवति, कुत्रचित् न भवति इति आशयः। तेन आरातीयः इति उदाहरणं तत्र दर्शितम्। तर्हि एतस्य अनित्यतायाः ज्ञापकं किमस्ति इति प्रश्नः। भवन्तः एवम् अनित्यमस्ति इति कथं वक्तुं शक्यते? एतस्य टिलोपस्य अनित्यतायाः किमपि प्रमाणं तु आवश्यकमेव अस्ति खलु। तर्हि यत्र आचार्यस्य नित्यतया प्रमाण तत्र लोपः आवश्यकः, तेन कारणेन तत्र बहिषष्टिलोपः इति वार्तिकम् उक्तमस्ति। बहिषष्टिलोपः इति वयं वार्तिकं पठितवन्तः आरम्भे। बहिस् इति शब्दस्य टिलोपः इति, बाहीकः इत्यादि उदाहरणानि वयं सद्यः सामान्यप्रकरणे स्टार्टिङ्ग् तत्र पठितवन्तः। बहिषः टिलोपः इति, बहिषष्टिलोपः इति। तर्हि बहिस् इति अव्ययमस्ति खलु, तर्हि तत्र अनेन वार्तिकेन टिलोपः तु भवत्येव। तर्हि पुनरपि आचार्यः किमर्थं तत्र टिलोपः उक्तः आचार्येण? तद् ज्ञापकं भवति। तद् व्यर्थो भूत्वा कस्य ज्ञापकं भवति? अत्र यत्र अत्र अव्ययानां भमात्रे टिलोपः इति नियमः अनित्यनियमः इति, तस्य कृते अनित्यनियमः इति दर्शयितुं तद् वस्तुतः ज्ञापकम्, तद् ज्ञापकमस्ति। तदेव तत्र इदानीं पश्यतु एकवारं टेक्स्ट् मध्ये। तत्र अव्ययानां भमात्रे टिलोपः अनित्यः अयं नियमः बहिषः टिलोपविधानात् इति, बहिषष्टिलोपविधानात् इति। तत्र बहिषष्टि षष्टि षष्टि बहिषः कथं विग्रह, बहिषः टिलोपविधानात् इति करणीयम् इति अवगन्तव्यम्। बहिषः टिलोपविधाव्ययानां भमात्रे टिलोपः अनित्योऽयं बहिषः
टिलोपविधानात् तेन इह न कुत्र आरातीयः शाश्वतीयः इत्यादि उदाहरणानि शाश्वत इति शब्दः शाश्वत शाश्वतीयः सर्वदा भवति इत्यर्थे शाश्वतम् इत्यस्य नित्यम् इत्यर्थः सर्वदा भवति इत्यर्थे सर्वदा भवः इति शाश्वत इति शब्दः शाश्वत इति शब्दात् शाश्वतं शब्दात् किं भवति तत्रापि एवं छ प्रत्ययः छ प्रत्ययस्य इ आदेशः तत्रापि टिलोपः नास्ति अनित्यकारणेन अव्ययानां भमात्रे टिलोपः इति वार्तिकस्य अनित्यतया तत्रापि किं नास्ति तत्रापि टिलोपः नास्ति तेन शाश्वतीयः इति रूपं भवति अन्यथा शाश्वीयः इति रूपं भवितुम् अर्हति स्म शाश्वीयः परन्तु शाश्वीयः इति रूपं नास्ति शाश्वतीयः इति रूपं भवति एते सर्वे शब्दाः बहु प्रचलिताः शब्दाः एतस्य व्युत्पत्तिं वयं न जानीमः प्रसिद्धशब्दाः त्यब्णेर्ध्रुव इति वक्तव्यम् इति अग्रिमं वार्तिकं किमस्ति वार्तिकं किमस्ति तत्र एक वार्तिकस्य नाम वार्तिकं किमस्ति त्यप्नेः ध्रुव इति वक्तव्यम् इति वार्तिकं त्यप्नेः ध्रुव इति वक्तव्यम् इति वार्तिकम् नि इत्यव्ययात् त्यप् स्यात् ध्रुवे गम्ये ध्रुवम् इत्युक्ते कः अर्थः ध्रुव इत्युक्ते स्थिरम् इत्यर्थः स्थिरं नित्यं स्थिरम् इत्यर्थे ध्रुव शब्द ध्रुवमपाये अपादानं परन्तु तत्रत्य ध्रुव शब्दस्य स्थिरम् इत्यर्थः नास्ति स्थिरमपि अर्थः अस्ति तत्र अस्थिरमपि अर्थः अस्ति ध्रुवमपाये अपादानमिति ध्रुवशब्दः अपि तत्र किं भवति ध्रुवशब्दस्य अपायः विश्लेषः तस्मिन् साध्ये यद् अवधिभूतं ध्रुव इति शब्दस्य अवधिभूतम् इत्यर्थः तत्र परन्तु ध्रुवशब्दस्य कः अर्थः नास्ति स्थिरः चलः अपि भवति अचलः अपि भवति तेन कारणेन धावतः अश्वात् पतति इत्यत्रापि पञ्चमीविभक्ति अपादानसंज्ञा भवति हाँ वार्तिकस्य अर्थं पश्यतु नि इत्यव्ययात् त्यप् स्यात् ध्रुवे गम्ये इति वार्तिकस्य अर्थः नि इत्यव्ययात् त्यप् स्यात् ध्रुवे गम्ये इति नित्यं भवति इत्यर्थे